श्रीनरनारायणदेव प्रार्थनास्तोत्रम्। अवतीर्य निजाक्षरात्परादिह मूर्त्यां बदरीवने स्थितः भुवि भारत जीव शर्मणे नरनारायण देव पाहि माम्। यदुपर्य भवत्कृपा तव स नरो द्रष्टुमिहार्हति क्षणम् नापरः सुरसत्तमोऽन्यथा नरनारायण देव पाहि माम्। प्रथितं च बृहदव्रतं त्वया जनताया निजधामलब्धये अवबोधनमुत्तमं भुवि नरनारायण देव पाहि माम्। जगतो जननं हि पालनं प्रलयं चापि करोषि नित्यदा रजसा तमसा च सत्त्वतो नरनारायण देव पाहि माम्। ऋषिरूपधरं तपश्चरं ह्यवमन्येत कदापि कश्चन स भवेत् सततं च नारकी नरनारायण देव पाहि माम्। तवर्मूर्तिरियं सुखाप्तये जनताया किल तापशान्तये मरणस्य जयाय नित्यदा नरनारायण देव पाहि माम्। जगदन्यतनुस्तथावितुं धरसि त्वं च युगे युगेऽद्य वै हरिकृष्णतनुस्त्वया धृता नरनारायण देव पाहि माम्। विधिशम्भुमुखामरव्रजश्चरणं ते सततं समर्चति परमाधरतश्च चिन्तति नरनारायण देव पाहि माम्। श्रीनरनारायण देव प्रार्थनास्तोत्रम्। अवतीर्य निजाक्षरात्परादिह मूर्त्यां बदरीवने स्थितः भुवि भारत जीव शर्मणे नरनारायण देव पाहि माम्। यदुपर्य भवत्कृपा तव स नरो द्रष्टुमिहार्हति क्षणम् नापरः सुरसत्तमोऽन्यथा नरनारायण देव पाहि माम्। प्रथितं च बृहदव्रतं त्वया जनताया निजधामलब्धये अवबोधनमुत्तमं भुवि नरनारायण देव पाहि माम्। जगतो जननं हि पालनं प्रलयं चापि करोषि नित्यदा रजसा तमसा च सत्त्वतो नरनारायण देव पाहि माम्। ऋषिरूपधरं तपश्चरं ह्यवमन्येत कदापि कश्चन स भवेत् सततं च नारकी नरनारायण देव पाहि माम्। तवर्मूर्तिरियं सुखाप्तये जनताया किल तापशान्तये मरणस्य जयाय नित्यदा नरनारायण देव पाहि माम्। जगदन्यतनुस्तथावितुं धरसि त्वं च युगे युगेऽद्य वै हरिकृष्णतनुस्त्वया धृता नरनारायण देव पाहि माम्। विधिशम्भुमुखामरव्रजश्चरणं ते सततं समर्चति परमाधरतश्च चिन्तति नरनारायण देव पाहि माम्। श्रीनरनारायण देव प्रार्थनास्तोत्रम्। अवतीर्य निजाक्षरात्परादिह मूर्त्यां बदरीवने स्थितः भुवि भारत जीव शर्मणे नरनारायण देव पाहि माम्। यदुपर्य भवत्कृपा तव स नरो द्रष्टुमिहार्हति क्षणम् नापरः सुरसत्तमोऽन्यथा नरनारायण देव पाहि माम्। प्रथितं च बृहदव्रतं त्वया जनताया निजधामलब्धये अवबोधनमुत्तमं भुवि नरनारायण देव पाहि माम्। जगतो जननं हि पालनं प्रलयं चापि करोषि नित्यदा रजसा तमसा च सत्त्वतो नरनारायण देव पाहि माम्। ऋषिरूपधरं तपश्चरं ह्यवमन्येत कदापि कश्चन स भवेत् सततं च नारकी नरनारायण देव पाहि माम्। तवर्मूर्तिरियं सुखाप्तये जनताया किल तापशान्तये मरणस्य जयाय नित्यदा नरनारायण देव पाहि माम्। जगदन्यतनुस्तथावितुं धरसि त्वं च युगे युगेऽद्य वै हरिकृष्णतनुस्त्वया धृता नरनारायण देव पाहि माम्। विधिशम्भुमुखामरव्रजश्चरणं ते सततं समर्चति। परमाधरतश्च चिन्तति नरनारायण देव पाहि माम्। श्रीनरनारायण देव प्रार्थना स्तोत्रम्। अवतीर्य निजाक्षरात् परादिह मूर्त्यां बदरीवने स्थितः भुवि भारत जीव शर्मणे नरनारायण देव पाहि माम्। यदुपर्य भवत्कृपा तव स नरो द्रष्टुमिहार्हति क्षणम् नापरः सुरसत्तमोऽन्यथा नरनारायण देव पाहि माम्। प्रथितं च बृहदव्रतं त्वया जनताया निजधामलब्धये अवबोधनमुत्तमं भुवि नरनारायण देव पाहि माम्। जगतो जननं हि पालनं प्रलयं चापि करोषि नित्यदा रजसा तमसा च सत्त्वतो नरनारायण देव पाहि माम्। ऋषिरूपधरं तपश्चरं ह्यवमन्येत कदापि कश्चन स भवेत् सततं च नारकी नरनारायण देव पाहि माम्। तवर्मूर्तिरियं सुखाप्तये जनताया किल तापशान्तये मरणस्य जयाय नित्यदा नरनारायण देव पाहि माम्। जगदन्यतनुस्तथावितुं धरसि त्वं च युगे युगेऽद्य वै हरिकृष्णतनुस्त्वया धृता नरनारायण देव पाहि माम्। विधिशम्भुमुखामरव्रजश्चरणं ते सततं समर्चति परमाधरतश्च चिन्तति नरनारायण देव पाहि माम्। इति श्रीनरनारायण देव प्रार्थनास्तोत्रं सम्पूर्णम्।